ಅಖಂಡ ಮಂಡಲಾ ಕಾರಂ ವ್ಯಾಪ್ತಂ ಎನ ಚರಾಚರಂ ತಪ್ಪದಂ ದರ್ಷಿತಂ ಎನ श्रीगुरवे नमः तस्मै श्री गुरवे नमः श्रीरामकृष्णः गोपीनां भावः कः इति जानासि वा तासां भावः वयं राधागणीयाः राधा अस्मदीया इति कश्चन भक्तः भक्तस्य अहङ्कारः सम्पूर्णतया नैव गच्छति वा श्रीरामकृष्णः भक्तस्य अहङ्कारः ಕಾಚಿತ್ ನಿರ್ಗಚ್ಚತಿ ಯಾ ಸಹ ಅಹಂಕಾರ ನಿರ್ಗಚ್ತಿ ತ ಭಕ್ ಬ್ರಹ್ಮಜ್ಞಾನ ಸಧಿಸ್ಥಿತಿ ಪ್ರನೋತಿ ಮದೀಯ ಅಹಂಕಾರ ಅರ್ಗತಿ ಬಹುಕಾಲ सङ्गीतस्य सरिगमपधनि इति सप्तसु स्वरेषु निस्वरे अधिकं कालं कण्ठं स्थापयितुं न शक्यते अधस्तनस्वरान् अवरुह्य आगन्तव्यं भवति अहं भगवतीं प्रार्थयामि हे मातः मह्यं ब्रह्मज्ञानं मा देहि इति पूर्वं साकारवादिनः अत्र अधिकतया आगच्छन्ति स्म अनन्तरम् आधुनिकब्रह्मज्ञानिनः ब्राह्मसमाजीयाः आगन्तुम् आरब्धवन्तः पूर्वं प्रायशः अहं समाधिं प्राप्य बाह्यज्ञानशून्यः भूत्वा अनुक्षणं हे मातः मह्यं ब्रह्मज्ञानं मादेहि इति प्रार्थनां करोमि स्म पण्डितः वयं यत् प्रार्थयामः तत् देवः यच्छति वा श्रीरामकृष्णः देवः कल्पतरुः वयं यत् प्रार्थयामः तत् निश्चयेन यच्छति किन्तु एकः विषयः भगवान् भावग्रही जनानां भावानुगुणं फलं लभ्यते रुदन अहं भगवती हे मातः मम विचार बुद्धि वज्राघातः भवतु इति प्रार्थयामिस्म पंडितः तर्हि भवति अपि विचार बुद्धिः आसीत्वा श्री राम आम् आसीत पंडिता तर ही भवान अस्माकम विचारबुद्धि ही अपि गच्छति इव आशीर्वादम करोतु भवता हा विचारबुद्धिया हा भवान कथम मुक्ता हा अभवते हा। अहो कथम कृत्वा परमहंसः किञ्चित् कालं तूष्णीकः भूत्वा पुनः इदानीं वदन्नस्ति श्रीरामकृष्णः भगवान् कल्पतरुः अस्माभिः प्रार्थितं सर्वं सः ददाति भगवान् कियन्ति वस्तूनि सृष्टवानस्ति अस्ति एतद् ब्रह्माण्डमेव तदीयः तस्य अनन्तानाम् ऐश्वर्याणां ज्ञानम् अस्मभ्यं किमर्थम् आवश्यकं यदि तानि अवगन्तुम् इच्छा अस्ति तर्हि आदौ तस्य साक्षात्कारः प्राप्तव्यः अनन्तरं सः एव सर्वम् आवेदयति कथमपि कृत्वा यदुमल्लिकस्य स्नेहं सम्पादयामः चेत् सः एव स्वस्य सर्वम् आवेदयति सर्वे हसन्तः सन्ति विचारमार्गः अतीवकठिनः पार्वती स्वपितरं गिरिराजं तात भवते ब्रह्मज्ञानम् आवश्यकं चेत् भवता साधुसङ्गः करणीयः इति उक्तवती